व्रतं चरिष्यामि तत्पब्रवीमि तस्य केयं तेनाध्या समिदमहमनृता सत्यमुपैमि स्वाहा। इदमग्न इदं नाम ॐ वायुव्रतपते व्रतं चरिष्यामि तत्पब्रवीमि तस्य केयं तेनाध्या समिदमहमनृता सत्यमुपैमि स्वाहा। इदं वायुवेदं नमामं ॐ सूर्यव्रतपते व्रतं चरिष्यामि तत्पब्रवीमि तस्य केयं तेनाध्या समिदमहमनृता सत्यमुपैमि स्वाहा। इदं सूर्याय इदं नमामं ॐ चन्द्रव्रतपते व्रतं चरिष्यामि तत्पब्रवीमि तस्य केयं तेनाध्या समिदमहमनृता सत्यमुपैमि स्वाहा। ॐ प्रदानं व्रतपते व्रतं चरिष्यामि तत्पब्रवीमि तस्य केयं तेनाध्या समिदमहमनृता इदमिन्द्राय व्रतपते इदं नमामः। अवघे राहिलं।